ಆಚಾರ್ಯಶಂಕರ ಜಯಂತಿ ಶುಭ ಸಂದರ್ಭೆ ವಯಂ ಸರ್ವೇಪಿ ಹೇಲಾಪುರಿ ಸಂಸ್ಕೃತ ಪಾಠಶಾಲಾಯಾಂ ಉಪಸ್ಥಿತಾ. ಏತಾವತ್ ಪರ್ಯಂತಂ ಅರವಿಂದರಾವ್ ಮಹಾಶಯ ದ್ವಾರಾ ಭವಂತಃ ಸರ್ವೇಪಿ ಶ್ರುತವಂತಃ ಸಂಸ್ಕೃತಸ್ಯ ಅವಶ್ಯಕತಾಂ ಅನುಭೂತವಂತಶ್ಚ. ಅರವಿಂದರಾವ್ ಮಹಾಭಾಗಾಃ ಯಥಾ ತೆಲುಗು ಭಾಷೆಯ ಭಾಷಣಂ ಕುರ್ವಂತಿ ತಥಾ ಸಂಸ್ಕೃತ ಭಾಷೆಯಾಪಿ ಸರಳಯಾ ರೀತ್ಯಾ ಭಾಷಣಂ ಕುರ್ವಂತಿ. ಇದಾನಿಂ ತೇಷಾಂ ಭವತಾಂ ಕೃತೆ ತೆಲುಗು ಭಾಷೆಯ ಬೋಧನಂ ಮುಖ್ಯಮಿತಿ ಕಾರಣತಃ ತೇ ಸಂಸ್ಕೃತೇನ ಉಪನ್ಯಾಸಂ ನ ಕೃತವಂತಃ. ತೇಷಾಂ ಸಂಸ್ಕೃತ ಉಪನ್ಯಾಸಃ ಅಪಿ ಅತೀವ ಸರಳಃ ಭವತಿ. ತದರ್ಥಂ ತದ್ಭಾಗಂ ಅಹಂ ಸ್ವೀಕೃತವಾನ್ ಯಥಾ ಪೂರ್ವಮೇವ. ಆಚಾರ್ಯ ಶಂಕರಾಣಾಂ ವಯಂ ಜಯಂತಿ ಮಹೋತ್ಸವಂ ಕುರ್ವಂತಃ ಸ್ಮಃ. ಶಂಕರಾಚಾರ್ಯಸ್ಯ ಕಾಲೇ ಯಾದೃಶಿ ಸ್ಥಿತಿ ಅಸ್ತಿ ಇದಾನೀಮಪಿ ತಾದೃಶಿ ಸ್ಥಿತಿ ಸರ್ವದಾ ವರ್ತತೆ. ತೈಃ ಯಥಾ ಸೂಚಿತಂ ಅಸ್ಮಾಭಿ ಸರ್ವೈರಪಿ ಸಂಸ್ಕೃತಸ್ಯ ಅಧ್ಯಯನಂ ಕರ್ತವ್ಯಮಿತಿ ಅಹಂ ಅಧಿಕಂ ಕಿಮಪಿ ನ ವದಾಮಿ. ಉದ್ಯೋಗಿನಃ ಸರ್ವೇಪಿ ಸಂಸ್ಕೃತಸ್ಯ ಅಧ್ಯಯನಂ ಕುರ್ಯುಃ. ಏವಮೇವ ಆಚಾರ್ಯ ಶಂಕರಾಣಾಮಪಿ ತತ್ವಂ ಸರ್ವತ್ರ ವ್ಯಾಪನೀಯಂ ಅಸ್ಮಾಭಿ. ಯದಿ ಆಚಾರ್ಯ ಶಂಕರಾಣಾಂ ತತ್ವಂ ಇದಾನಿಂ ಪುನಃ ನ ಪ್ರಾರಭ್ಯತೆ ಅಥವಾ ನ ಸ್ಥಾಪ್ಯತೆ ತರ್ಹಿ ಪ್ರಪಂಚಸ್ಯ ಅಶಾಂತಿರೇವ ಪುನಃ ಪುನಃ ಭವಿಷ್ಯತಿ. ಯಥಾ ಷಣ್ ಮತಾನಿ ದೋಷಯುಕ್ತಾನಿ ಸರ್ವಾಣಿ ಅಪಾಕೃತ್ಯ ಏಕಮೇವ ಅದ್ವೈತಂ ಸರ್ವತ್ರಾಪಿ ಸ್ಥಾಪಿತವಾನ್ ಅಭೇದೇನ ಸಮನ್ವಯೇನ ಚ ಸರ್ವೇಷಾಮಪಿ ಮತಾನಾಂ ಏಕ ಲಕ್ಷ್ಯ ಭೂತಾನಿ ಕೃತವಾನ್ ಸರ್ವಮತಾನಿ ಅಪಿ ಸಂಸ್ಕೃತವಾನ್ ತಥಾ ಇದಾನೀಮಪಿ ಅಸ್ಮಾಕಂ ಬುದ್ಧಿ ಪರಿವರ್ತನಂ ಆವಶ್ಯಕಂ. ಏಕಃ ನೂತನಃ ಆಚಾರ್ಯ ಶಂಕರಃ ಪುನಃ ಆವಿರ್ಭವೇತ್ ಇತಿ ವಯಂ ಸರ್ವೇಪಿ ಚಿಂತಯಾಮಃ. ಕಃ ತಾದೃಶಃ ಶಂಕರಾಚಾರ್ಯಃ ಭವತಿ ಇತ್ಯುಕ್ತೆ ಯಃ ಅದ್ವೈತಂ ಪಠತಿ ಯಃ ಸಂಸ್ಕೃತಂ ಪಠತಿ ಯಃ ಸರ್ವತ್ರ ಸಮನ್ವಯಂ ಕರೋತಿ ಯಃ ವೇದಶಾಸ್ತ್ರಾಣಿ ಸಮ್ಯಕ್ ಜಾನಾತಿ ಏವಂ ಸಾರಾಂಶಮಪಿ ಜಾನಾತಿ ಪುರಾಣಾನಿ ಅವಗಚ್ಚತಿ ತಾದೃಶಃ ಪ್ರಯತ್ನಃ ಅಸ್ಮಾಭಿಃ ಕರ್ತವ್ಯಃ. ತಾದೃಶ ಪ್ರಯತ್ನಃ ನ ಭವತಿ ಚೇತ್ ಪುನಃ ಅಸ್ಮಾಕಂ ಭಾರತದೇಶಸ್ಯ ಗೌರವಂ ನ ಭವತಿ. ಲೋಕೇ ಧರ್ಮಾವತಾರಃ ಏವಂ ಜ್ಞಾನಾವತಾರಶ್ಚ ದ್ವಿಧಾ ಸಂತಿ. ತತ್ರ ವಿಷ್ಣುಃ ಧರ್ಮಸ್ಥಾಪನಾರ್ಥಂ ಅವತಾರಂ ಕೃತವಾನ್ ದಶವಿಧ ಅವತಾರಾಣಿ ಅವತಾರಾನ್ ವಿಷ್ಣುಃ ಧೃತವಾನ್ ಧರ್ಮ ಸಂಸ್ಥಾಪನಂ ಕೃತವಾನ್. ಶಿವಃ ಜ್ಞಾನ ಅವತಾರಾನ್ ಧೃತ್ವಾ ಕೃತೇ ಶ್ರೀ ದಕ್ಷಿಣಾಮೂರ್ತಿಃ ತ್ರೇತಾಯಾಂ ದತ್ತಯೋಗಿರಾಜ್ ದ್ವಾಪರೇ ವ್ಯಾಸ ಭಗವಾನ್ ಕಲೌ ಶ್ರೀ ಶಂಕರ ಸ್ಮೃತಃ ಇತಿ. ಏವಂ ಕೃತಯುಗೇ ದಕ್ಷಿಣಾಮೂರ್ತಿ ಅವತಾರಂ ತ್ರೇತಾಯುಗೇ ದತ್ತಾತ್ರೇಯ ಅವತಾರಂ ದ್ವಾಪರೇ ವ್ಯಾಸಾವತಾರಂ ಏವಂ ಕಲಿಯುಗೇ ಅಪಿ ಆಚಾರ್ಯ ಶಂಕರಾವತಾರಂ ಧೃತ್ವಾ ಸರ್ವೇಷಾಮಪಿ ಅಜ್ಞಾನಂ ನಿವಾರಿತವಾನ್. ಅತಃ ತಾದೃಶ ಅಜ್ಞಾನ ನಿವಾರಕಾಃ ವಯಂ ಸರ್ವೇಪಿ ಭವಾಮಃ. ಯದಿ ಅಸ್ಮಾಕಂ ಹೃದಯೇ ಸಂಸ್ಕೃತಂ ಅಸ್ತಿ ಯದಿ ಅಸ್ಮಾಕಂ ಪುತ್ರಾಃ ಸಂಸ್ಕೃತಂ ಪಠಂತಿ ಯದಿ ಅಸ್ಮಾಕಂ ಪರಿಸರೇ ವಾತಾವರಣೇ ವೇದಶಾಸ್ತ್ರ ಸಮನ್ವಯ ಸಿದ್ಧಾಂತಃ ಪುರಾಣ ವಿಜ್ಞಾನಂ ಏವಂ ತೈಃ ಉಕ್ತರೀತ್ಯಾ ಅಸ್ಮಾಕಂ ಸಂಪ್ರದಾಯಃ ಅಸ್ಮಾಕಂ ಧರ್ಮಃ ಕಃ ಇತಿ ಜ್ಞಾನಂ ಅಸ್ಮಾಭಿಃ ಸಂಪ್ರಾಪ್ತವ್ಯಂ. ಯದಿ ಅಸ್ಮಾಕಂ ಧರ್ಮ ವಿಷಯೇ ಅಹಂ ನೂತನಂ ವಿಷಯ ನ ವದಾಮಿ ಉಕ್ತಮೇವ ವಿಷಯಂ ಸಂಸ್ಕೃತದ್ವಾರಾ ವದಾಮಿ. ಯತಃ ಸಂಸ್ಕೃತಂ ಶ್ರಾವಣೀಯಂ ಸಂಸ್ಕೃತಂ ನ ಶ್ರಾವ್ಯತೆ ತರ್ಹಿ ಸಂಸ್ಕೃತಂ ಕಠಿಣಮಿತಿ ಏಕಃ ಪ್ರವಾದಃ ಆಂಗ್ಲೇಯೈಃ ಏವ ಸ್ಥಾಪಿತಃ. ಪೂರ್ವ ಯಥಾ ದ್ರವಿಡ ಆರ್ಯ ದ್ರವಿಡ ಭೇದಃ ಯಥಾ ಆಂಗ್ಲೇಯೈಃ ಸ್ಥಾಪಿತಃ ಸ್ಥಾಪಿತಂ ತಮೇವ ಭಾವಂ ಅಧುನಾ ಪರಿಪಾಲಕಾಃ ಅಪಿ ತಥೈವ ವರ್ಧಯಂತಿ. ಏವಮೇವ ಸಂಸ್ಕೃತ ಭಾಷಾಯಾಃ ವಿಷಯೇ ಭೇದಮಪಿ ಏವಮೇವ ಪ್ರಕಟಯಂತಿ. ಭಾಷಾಃ ಸರ್ವಾಃ ಅಪಿ ಸಂಸ್ಕೃತ ಜನ್ಯಾಃ ಏವ.
सर्वाः भाषाः द्रविडभाषा द्रविडशब्दः अपि तुरु इति धातोः भवति एवं तेलुगु शब्दस्य मूलरूपं वयं जानीमः त्रिलिङ्ग इति शब्दादेव भवति एवं मलयाल शब्दमपि वयं चिन्तयामः मलये अलतीति मलयालमिति एवं तस्य शब्दस्य निर्वचनं कर्णे अटतीति कर्णाटमिति अतः एका एव भाषा देशस्य सर्वस्यापि एका भाषा भाषाराज्यविभागं कृत्वा पाश्चात्याः अस्मान् भाषाभेदेन दूरीकृतवन्तः इदानीं वयमपि तत् सम्यक् भाषाराज्यविभागस्य दुरभिप्रायं न ज्ञात्वा वयं भवतः भाषा भिन्ना मम भाषा भिन्ना इति वयं चिन्तयामः किन्तु अहं विज्ञापयामि अस्माकं सर्वेषामपि एकैव भाषा तेलुगु संस्कृतभाषयोर्भेदः नास्ति एवं मलयालसंस्कृतयोः भेदः नास्ति एवं कर्णाटकसंस्कृतयोर्भेदः नास्ति एवं द्रविडसंस्कृतयोरपि भेदः नास्ति हिन्दीसंस्कृतयोः गुर्जरसंस्कृतयोः वङ्गसंस्कृतयोः अङ्गसंस्कृतयोः कलिङ्गसंस्कृतयोः अपि भेदः नास्ति अतः एतादृशचिन्तनम् अस्माभिः न क्रियते तर्हि अस्माकं देशस्य रक्षणं भवति न भवति देशस्य रक्षणं द्विधा भवति सैनिकाः रक्षन्ति रक्षकभटाः रक्षन्ति वयमपि यदि रक्षणं न कुर्मः तर्हि रक्षकभटाः अपि रक्षणं कर्तुं न शक्नुवन्ति तेपि विभेदमेव कुर्वन्ति एवं सैनिकाः अपि रक्षणं न कुर्वन्ति यदि वयं संस्कृतिं संस्कृतं द्वयं यदि जानीमः संस्कृतिरक्षां संस्कृतरक्षां प्रारम्भे महोदयः आरम्भे उक्तवान् संस्कृतिरक्षा संस्कृतरक्षा एतद्द्वयमपि आवश्यकमिति उक्तवान् मैलवकनृसिंहमहोदयः अतः संस्कृतिरक्षां संस्कृतरक्षां यदि वयं न कुर्मः तर्हि देशस्य रक्षा न भवति यतः वयं स्वार्थपराः भूत्वा अस्माकमेव हितं वयं चिन्तयामः पार्श्वे जनस्य हितं न चिन्तयामः अन्यकुटुम्बस्य चिन्तनं न कुर्मः केवलम् उदरपूर्णमेव जीवनमिति चिन्तयामः अर्थ एव प्रधानः काम एव प्रधानः इति चिन्तयामः धर्मस्य स्वरूपं न जानीमः मोक्षस्यापि स्वरूपं न जानीमः अस्माकं ज्ञानम् अस्माकं न भवति अस्माकं ऋषिषु अस्माकं विश्वासः न भवति अस्माकं ग्रन्थेषु अस्माकं पाठनबुद्धिः पठनबुद्धिर्न भवति तर्हि कथं देशस्य रक्षणं भवति एतादृशसंस्कारः देशजनानाम् अस्ति चेदेव रक्षकभटाः अपि रक्षणं कर्तुं शक्नुवन्ति एवं सैनिकाः अपि देशस्य रक्षणं कर्तुं शक्नुवन्ति यदि जनानां सर्वेषामपि संस्कृत्यौ प्रीतिर्नास्ति संस्कृतभाषायां प्रीतिर्नास्ति रक्षकभटाः अपि रक्षणं कर्तुं न शक्नुवन्ति सैनिकाः अपि रक्षणं कर्तुं न शक्नुवन्ति अतः केवलं सैनिकाधीनं देशरक्षणं केवलं रक्षकभटाधीनं नव ग्रामादीनां रक्षणम् इति यदि वयं चिन्तयामः तर्हि अस्माकं रक्षणं नैव भवति वयं सर्वथा अनर्थं प्राप्नुमः अतः इदानीं भाषा किं करोति इत्युक्ते भाषा एव देशस्य रक्षणं करोति यदि संस्कृतभाषा न भवति तर्हि देशस्य रक्षणं नास्ति आदिशङ्कराचार्याः आ केरलतः आ काश्मीरम् आ पूर्वसमुद्रतः आ पश्चिमसमुद्रं सर्वत्रापि अटितवान् कया भाषया भाषणं कृतवान् यदि एषः केरलीयः इत्युक्ते आचार्यशङ्करस्य उत्तरदेशे कथं सम्माननं भवति अतः सर्वेषामपि भाषाप्रीतिः आवश्यकी यथा द्रविडजनानां तमिळभाषाजनानां तमिळभाषायां यथा प्रीतिः तथा अस्माकं सर्वेषामपि न केवलं अस्माकं तमिळजनानामपि संस्कृते प्रीतिः भवेत् इदानीं संस्कृतभारतीद्वारा महान् प्रयत्नः क्रियते चेन्नैनगरे संस्कृतभारतीप्रयत्नद्वारा द्विशतपाठशालासु सर्वत्रापि बाल्यतः एव संस्कृतशिक्षणं सर्वेपि प्राप्नुवन्ति पूर्वं पञ्चवर्षपूर्वं कुत्रापि संस्कृतं नास्ति किन्तु संस्कृतभारत्याः प्रयत्नद्वारा द्विशतं पाठशालासु संस्कृतस्यैव अध्यापनं स्वीकुर्वन्तस्सन्ति अतः एवं संस्कृतभाषा एका एव सकलभेदनिवारिणी एवं न केवलं भारतीयानामेव भेदं न निवारयति एवं विश्वस्यापि ये ये भेदास्सन्ति तेषां सर्वेषाम् अपि भेदानाम् एकैकनिवारकसाधकं संस्कृतम् एकैकनिवारकसाधकम् अद्वैतं तत्त्वमस्ति अतः एतद्वयमपि चिन्तयन् आदिशङ्कराचार्यः
येन मार्गेण गतवान् सैव मार्गः अस्माकम् इदानीमपि शरणमिति पूर्वं पुराणानां चिन्तनं महोदयः उक्तवान् अहं चरितचर्वणं न करोमि पुराणानां चिन्तनम् अतः अथवा धर्मशास्त्रस्य चिन्तनम् एवं वेदान्तस्य चिन्तनम् एवमेव एतदेव अधिकमासीत् एतेषां वेदान्तशास्त्रविषयाणाम् एवं पुराणविषयाणाम् एवं धर्मशास्त्रविषयाणां रक्षणार्थमेव विविध व्याकरण मीमांसा न्याय आदिशास्त्राणां रक्षणम् आवश्यकं जातम् किन्तु इदानीं व्याकरणन्यायशास्त्रादिरक्षणं कुर्वन्ति किन्तु अङ्गिशास्त्राणां रक्षणं न भवति अद्वैतशास्त्रस्य रक्षणं न भवति पुराणानां रक्षणं न भवति धर्मशास्त्रस्य रक्षणं न भवति अतः यदि संस्कृतं जानीमः अद्वैततत्त्वं प्राप्तुं शक्नुमः संस्कृतं यदि जानीमः पुराणानि सरलया रीत्या वयमेव पठितुं शक्नुमः अतः संस्कृताध्ययनम् उद्योगार्थं न महोदय उक्तरीत्या मातापितृभक्ति कल्पनं कथं भवति यदि मातुः वृत्तिं वयं स्वीकुर्मः तदा मातरि भक्तिर्भवति यदि पितृवृत्तिं वयं स्वीकुर्मः तदा पितृभक्तिर्भवति मातृवृत्तिः पुत्रस्य नास्ति पितृवृत्तिः मातृवृत्तिः पुत्र्याः नास्ति पितृवृत्तिः पुत्रस्य नास्ति अतः मातापितृभक्तिः एव नष्टा अतः इदानीं महोदयः सम्यक् सूचनं कृतवान् यः गणना अधिकारी भवति सः स्वपुत्रस्य संस्कृताध्ययनं कृत्वा स्वयमेव गणनविषयं पाठयति यः न्यायवादी भवति न्यायवादी स्वपुत्रस्य न्यायशास्त्रं स्वयं बोधयति एवं संस्कृतमपि बोधयति एवमेव व्यापारशास्त्री स्वपुत्रस्य व्यापारशास्त्रं बोधयति स्वयमेव संस्कृतमपि बोधयति अतः एकैव विद्या वर्तते सा विनयं ददाति विद्या ददाति विनयम् इत्युक्ते संस्कृतविद्या एव विनयं ददाति अन्यविद्या विनयं न ददाति विनयः नाम कः इत्युक्ते వినయః ఇత్యుక్తే ఇతోపి జ్ఞాతవ్యం మమ అస్తి ఇంకా నేను తెలుసుకోవాల్సిన అవసరం ఉన్నది అనేటువంటి భావన అది వినయం అది పోయిన తర్వాత అందరికీ కూడా అవినయమే సాధనమవుతుంది తప్ప వినయము సాధనం కాదు పరవృత్తితో ఇంతపూర్వం స్పర్ధాం త్యజతానన్నారు ఈ స్పర్ధ ఒకటి మనం కూడా వదిలిపెట్టాలి పాశ్చాత్యులకే స్పర్ధయా వర్ధతే విద్య గాని మనకు శ్రద్ధయా వర్ధతే విద్య శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ అని ఉంది కాబట్టి శ్రద్ధావాన్ లభతే జ్ఞానం నటు స్పర్ధావాన్ లభతే జ్ఞానం స్పర్ధ అంటే తత్రైవ అవినీతే ఆరంభ ఎత్ర స్పర్ధ భవతి తత్ర అవినీతే ఆరంభ అన్యః పురతః న గచ్చతు అహమేవ పురతః గచ్చామి అహమేవ విజయం ప్రాప్స్యామి అన్యస్య అపజయః భవతు ఇది చింతనం అవినీతి చింతనే తత్ర మూలం వర్తతే అతః ఆధునిక విద్యాః న విద్యాః కేవలం సంస్కృత విద్యా ఏవ విద్య అతః జీవనార్థం యా కాచిత్ విద్యా భవతు చింతా నాస్తి కింతు హేళాపురి సంస్కృత పాఠశాలాయాం సర్వేపి వయోవంతః సర్వ వయోజనాః బాలాః యువకాః సర్వేపి వృద్ధాః అపి సంస్కృత అధ్యయనం అద్యైవ పునః ఆరంభం కృత్వా పునః నూతన వైభవం అత్ర ఆనయంతు ఇతి అహం వదామి అహం విజ్ఞాపయామి ఏవమేవ అత్ర పూర్వం భేకప్లుతి మండలీక జంపనాచార్య రక్షిత హేళాపురి పాఠశాల సంస్కృతాయ పునర్జయ అహం విజ్ఞాపయామి భేకప్లుతి భేకప్లుతి ఇత్యుక్తే కప్పగంతుల మండలీక ఇత్యుక్తే మండలీక వెంకటశాస్త్రి ఏవం జంపన ఇత్యుక్తే జంప నరసింహమూర్తి మహోదయ ఏతేషాం గృహనామవతాం ఆచార్యాణం ద్వారా అత్ర సంస్కృత పాఠశాల రక్షిత ఏకప్లుతి మండలీక జంపనాచార్య రక్షిత హేళాపురి పాఠశాల సంస్కృతాయ పునః జయే సర్వోత్కర్ష ప్రకాశం ప్రాప్నుతాత్ ఇతి అహం భగవంతం ప్రాప్నోమి ఏవమత్ర ఆగత్య అస్మాకం కృతే అతీవ నూతన స్ఫూర్తిం నూతనాం శక్తిం నూతన ఉత్సాహం కల్పితవాన్ మహోదయ అజ్ఞానహానికరణం శ్రీరామ సరసీ భవం అద్వైత మకరందాఢ్యం అరవిందం నుమః చితం ఇది అహం విజ్ఞాపయామి అజ్ఞానహానికరణం కరణమిది అస్తి మహోదయస్య నామని అతః కిం కరణమిత్యుక్తే అజ్ఞానహానికరణం ఏవం శ్రీరామ సరసీభవం శ్రీరామచంద్ర మహోదయస్య సేవాం కృత్వా అర్ధరాత్రమపి పఠితవాన్ మహోదయః సూచితవాన్ అస్మాకం కృతే సమయః न लभ्यते तथापि नववादने दशवादने वा संस्कृताध्ययनं कृत्वा एव निद्रा कर्तव्या अतः वयं सर्वेपि
अत्र पुनः किञ्चित् उत्साहपूर्णाः भूत्वा उद्योगिनः सर्वेपि अत्र प्रविशन्तु, प्रविशामः, वयमपि मध्ये मध्ये अत्र आगच्छामः, अत्र संस्कृतस्य विशेषचिन्तनं भवतु, भाषणशक्तिः भवतु, संस्कृतभाषा तेलुगुभाषा इति भेदं कृपया तिलोदकाय समर्पयन्तु। अतः संस्कृतभाषा तेलुगुभाषा इति न भिन्ने भाषे, एका एव भाषा। अतः इदानीं मोडर्न् पाठशालासु संस्कृतं नास्ति, अनन्तरम् इण्टर्मीडियेट् मध्येपि संस्कृतं न भवति, अस्माकं कापि बाधा न भवति। कारणम् अस्माकम् उद्देशः अस्माकं पुत्रः वैद्यः भवतु, अस्माकं पुत्रः इञ्जिनियर् भवतु, अस्माकं पुत्रः गणनाधिकारी, रक्षणाधिकारी, सर्वाधिकारी भवतु, संस्कृताधिकारी न भवतु इति अस्माकं चिन्तनं। तर्हि भारतदेशः कथं भवति? भारतः भायां रतः भारतः, भाशब्दस्य धर्मः इत्यर्थः, भाशब्दस्य ज्ञानमित्यर्थः। वयं ज्ञाने रतिर्नास्ति, धर्मे रतिः नास्ति, तर्हि आचार्यपुरुषाणां विषये श्रद्धापि न भविष्यति। अतः एतादृशः महान् प्रमादः यः वर्तते, तस्य प्रमादस्य निवारणं कर्तुं वयमेव प्रयत्नं कुर्मः इत्युक्त्वा अत्र बालिकाः बालकाः सम्यक् प्रयोगं कृतवन्तः, तद्दृष्ट्वा अतीव आनन्दः जातः। बालपिककुलं मधुरसंस्कृत पञ्चमस्वरकूजितम्, शृणु श्रवण सुखप्रदं कविसुभाषित कलकिलकिलं, पश्य विश्वहितास्पदं त्यागारुणं कलयागतं, ज्ञानभानुमुपास्महे यो यो न प्रेरयेत्, धियो यो न प्रेरयेत्, जागृहित्वं भारतीय प्रभातं समुपस्थितं, संस्कृतज्ञ प्रयामश्चल वयं रात्रे जागृयाम, वयं रात्रे जागृयाम इति वयं सर्वेपि प्रथमं महोदयस्य वचनद्वारा पुनः जागृताः भवेम इत्युक्त्वा संस्कृत अध्ययनं बहु कर्तव्यं, बहूनि शास्त्राणि सन्ति। केवलं व्याकरणम् इत्यादिकं वयं चिन्तयामः, किन्तु विद्यारण्यस्वामिनः गौरीर्मिमाय सलिलानि तक्षत्येकपदि द्विपदि सा चतुष्पदी इति मन्त्रस्य एकं व्याख्यानं कृतवान्। तद्व्याख्यानमहं पठित्वा विरमामि। गौरी श्रीर्भारती गीर्वात् वेदमाता सरस्वती, गौरी श्रीर्भारती गीर्वात् वेदमाता सरस्वती, सा सहस्राक्षरा भाषा जगतामुपजीवनी, सा सहस्राक्षरा भाषा इत्युक्ते संस्कृतभाषा, सा सहस्राक्षरा भाषा जगतामुपजीवनी, गौरी श्रीर्भारती गीर्वात् वेदमाता सरस्वती, तरङ्गापयन्ती सलिलानि अभिद्योतयन्ती वफेनान्, तरङ्गापयन्ती सलिलानि अभिद्योतयन्ती वफेनान्, गौरी श्रीर्भारती गीर्वात् वेदमाता सरस्वती, सा प्रणवात्मा चैकपदी, सावित्री व्याघृतिर्द्विपदी, सर्यजुस्सामाथर्वणैः सा विभान्ति चतुष्पदी, गौरी श्रीर्भारती गीर्वात् वेदमाता सरस्वती, शिक्षा व्याकरणच्छन्दः कल्पनिरुक्तज्योतिषैः, पुराणैः धर्मसद्ग्रन्थैः साष्टापदी भगवती, मीमांसान्यायसाङ्ख्यैर्वया मीमांसान्यायसाङ्ख्यैर्या, योगपाशुपतागमैः आयुर्वेदधनुर्वेद गान्धर्वैः सा नवपदी, गौरी श्रीर्भारती गीर्वात्
वेद माता सरस्वती यथोक्ता चरण कृत्यैः विविधं फलं खरन्ति परदेवता सा वाङ्मयी प्रतिष्ठिता परमे व्योमनी गौरी श्रीर्भारती गीर्वाक् वेद माता सरस्वती विद्यारण्य कृपा सारा विनयाभूषणोज्ज्वला विद्यारण्य कृपा सारा विनयाभूषणोज्ज्वला जगत कल्याण संकल्पा जगत कल्याण संकल्पा जगत कल्याण संकल्पा ब्राह्मी शिवकारिणी जगत कल्याण संकल्पा ब्राह्मी सा शिवकारिणी गौरी श्रीर्भारती गीर्वाक् वेद माता सरस्वती समुद्रावयंती सलिलानि अभिद्योदयंती वफेनान् तरंगापयंती शब्दान् प्रोदयंती चार्थान् गौरी श्रीर्भारती गीर्वाक् वेद माता सरस्वती तादृश संस्कृत भारत्यां संस्कृत भाषायां विद्यमानानि शास्त्राणि सर्वाणि यदि वयं न पठामः तासां तेषां शास्त्राणां सर्वेषामपि निरुपयोगिता भवति अतः वयं किञ्चित् आग्रहं कृत्वा श्रद्धां कृत्वा वयं भक्तिमपि कृत्वा अस्माकं ऋषिषु श्रद्धां कृत्वा एतदध्ययनं कर्तुम् अस्माकमेव अवसरः इत्युक्त्वा